नित्यं चंद्रसिंहगुरुं भजे श्री सच्चिदानंद शिवाभिनव्य नृसिंह भारत अभिधान्यतीन्द्रान् विद्यानिधीन् मंत्रनिधीन् सदात्मनिष्ठान् भजे मानव शंभुरूपान् सदात्मध्यान निरतं विषयेभ्यः परान्मुखं नौमि शास्त्रेषु निष्णातं चंद्रशेखर भारती विवेकिनं महाप्रज्ञं धैर्योदार्यक्षमानिधिं सदाभिनव पूर्वन्तं विद्यातीर्थगुरुं भजे अज्ञानाञ्जाह्नवीतीर्थं विद्यातीर्थं विवेकिनां सर्वेषां सुखदं तीर्थं भारतीतीर्थमाश्रये विद्याविनयसम्पन्नं वीतरागं विवेकिनं वन्दे वेदान्ततत्त्वज्ञं विधुशेखर भारती न कर्मणा न प्रजयाधनेन त्यागेनैके अरुदत्वमानशुः परेण नाकं निहितं गुहायां विभ्राजते तद्यतयो विशन्ति वेदांत विज्ञान सुनिश्चितार्थाः सन्न्यासयोगाद्यतयः शुद्ध सत्त्वाः ते ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्ते सर्वे दह्रं विपाकं परमेश्वभूतं यत्पुण्डरीकं पुरमध्यसर्गस्थम् तत्रापि दह्रं गगनं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य परस्य महेश्वरः श्रीमत्परमहंस परिव्राजकाचार्यवर्या पदवाक्यप्रमाणपारावारपारेणा यमनियमासनप्राणायामप्रत्याहारधारणाध्यानसमाध्यष्टाङ्गयोगानुष्ठाननिष्ठा तपश्चक्रवर्ते अनाद्यविच्छिन्न श्रीशङ्कराचार्यगुरुपरम्परा प्राप्ता षड्दर्शनस्थापनाचार्या व्याख्यानसिंहासनाधीश्वरा सकलनिगमागमसारहृदया साङ्ख्यत्रयप्रतिपादका वैदिकमार्गप्रवर्तका सर्वतन्त्रस्वतन्त्रा आदिराजधानी विद्यानगरमहाराजधानी कर्णाटकसिंहासनप्रतिष्ठापनाचार्या श्रीमद्राजाधिराजगुरु भूमण्डलाचार्या ऋष्यशृङ्गपुरवराधीश्वरा तुङ्गभद्रातीरवासी श्रीमद्विद्याशङ्करपादपद्माराधका श्रीमज्जगद्गुरु श्रीमदभिनवविद्यातीर्थमहास्वामि गुरुकरकमलसञ्जाता श्रीमज्जगद्गुरु श्रीभारतीतीर्थमहास्वामिनां तत्करकमलसञ्जाता श्रीमज्जगद्गुरु श्रीविधुशेखरभारतीमहास्वामिनां च चरणारविन्दयोः साष्टाङ्गप्रणामान् समर्पयामः श्रीगुरुभ्यो नमः हरेः ॐ गणपतिं भवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्र्यवतु आनो दिवो बृहतः पर्वतादा सरस्वती यजता गन्तु यज्ञम् हवन् देवी जुजुषाणा घृता चेशग्मान्नो वाचमुषति शृणोतु वाग्देव्यै नमः वायवस्थो पायवस्थ देवो वत्सविता प्रार्पयतु श्रेष्ठतमाय कर्मण आप्यायध्वमघ्निया मूर्जस्वतेः पयस्वतेः प्रजापतीर्णमेवायक्ष्मामावस्ते न ईशतमाघशगुंसो रुद्रस्य हेतिः परिगोर्णक्तो ध्रुवा अस्मिन् गोपदौ स्यात बह्वीर्यजमानस्य पशोन्पाहि ॐ
स्वस्ति नो मिमेतामश्विना भगः स्वस्ति देव्यतिरनर्वणाः स्वस्ति पूषा असुरो दधातन स्वस्ति द्यावा पृथिवीसु केतुनाः स्वस्तये वायुमुपब्रवामहै सोमम् स्वस्ति भुवनस्य यस्पतिः बृहस्पतिं सर्वगणं स्वस्तये स्वस्तय आदित्यासो भवन्तु नः विश्वे देवानो अद्य स्वस्तये वैश्वानरो वसुरग्ने स्वस्तये देवा भवन्तु भव स्वस्तये स्वस्तिनो रुद्रः पात्वं हसः स्वस्ति मित्रा वरुणा स्वस्ति पथ्ये रेवती स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नो अदिते गृधि स्वस्ति पन्था मसुररेम सूर्या चन्द्रमसा इव पुनर्दधता घ्नता जानता संगमे महि स्वस्य जनन्तार्क्षमरिष्टनेमिं महद्भूतं वाजसं देवतानाम् असुरघ्नमिन्द्रसखं समत्सु बृहद्यशो नाममिवारुहेम अम्भोमुचमाङ्गिरसङ्गयन् च स्वस्त्यात्रेयं मनसा चतार्क्ष्यम् प्रयतपाणिः शरणं प्रपद्ये स्वस्ति संबाधेष्वभयन्नो अस्तु पातु न इन्द्रक्षुमन्दं चित्रं ग्राभं संग्रभाय महाहस्ते दक्षिणेन विद्माहित्वा तु विकोर्मिन्तु विदेष्णन्तु विमघम् तुभिमात्रमवोभिः नहि त्वा शूरदेवानमर्ता सोऽहित्सन्दम् भीमन्नगाम् भारयन्ते एतोऽन्विन्द्रं स्तवामेषानं वस्व स्वराजम् नराधसामर्थिषन्नः शतुपगासि शच्छ्रवत्सामगीयमानम् अभिराधसा जुगुरत् आनो भरदक्षिणेनाभिसव्येन प्रमृषा इन्द्रमानो वसोर्निर्भाक् उपक्रमस्वाभरधृषता धृष्णो जनानाम् सोष्टरस्य वेदाः इन्द्रय उनुते अस्ति वाजो विप्रेभिः सनित्वः अस्माभिः सुतं सनुहि सद्यो युवस्ते वाजा अस्मभ्यं विश्वश्चन्द्राः वशैश्चमक्षो जरन्ते निषुषीदगणपते गणेषु त्वामाहुर्विप्रथमं कवीनां न हृदे त्वत्क्रियते किञ्चनारे महामर्गं मघवन् चित्रमर्च अभिख्यानो मघवन्नाथमानान् सखे बोधि वसुपते सखीनाम् रणं ग्रधिरणग्रत्सत्य सुष्मा भक्ते चिदा भजाराय अस्मान् गणानां त्वा गणपति गुमहवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आन शृण्वन्नोतिभिः सीदसादनम् जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानावेव सिन्धुन्दुरितात्यग्निः
तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टाम् दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पोश्च पृथ्वी बहुला न उर्वी भवतो गायतनया यशयोः विश्वानि नो दुर्गः जातवेदस्सिन्धुन्ननावादुरिताधिपर्षि अग्ने अत्रिवन्मनसा गृणानो अस्माकं बोध्यविता तनूनाम् प्रतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमात्सधस्तात् सरः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषि कमीड्यो अध्वरेषु सनाच्च होतानव्यश्च सत्सि स्वाञ्चाग्ने तनुवं विप्रयस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तन्तवेन्द्रविष्णोरनुसञ्चरेम नागस्य पृष्ठमभिसंवसानो वैष्णवी लोक इह मादयन्ता कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गः प्रचोदयात् सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः अणोरणीयान् महतो महीयानात्मा गुहायान्निहितोऽस्य जन्तोः तमक्रतुं पश्यति वीतशोको धातुः प्रसादान्महिमानमीशम् सप्त प्राणाः प्रभवन्ति तस्मात् सप्तार्चिषः समिधः सप्त जिह्वाः सप्त इमे लोकायेषु चरन्ति प्राणा गुहाशयान्निहिताः सप्त सप्त अधः समुद्रा गिरजश्च सर्वेऽस्मात् स्यन्दन्ते सिन्धवः सर्वरूपाः अधश्च विश्वा ओषधयोरसाच्चरेणैष भूतस्तिष्ठत्यन्तरात्मा ब्रह्मा देवानां पदवेः कवीनां ऋषिर्विप्राणां महिषो मृगाणाम् श्येनागृध्राणागस्वधिदर्वनागुं सोमः पवित्रमत्येतिरेभन् अजामे काल्लोहितशुक्लकृष्णां बह्वीं प्रजां जनयन्ति गुं सरूपाम् अजो ह्येकोजुषमाणो नुषेते जहात्येनां भक्तभोगामजोऽन्यः अगुंसश्युतिषद्वसुरन्तरिक्षसद्भोता वेदिषदतिथिर्दुरोणसत् नृषद्वरसदृतसद्व्योमसदब्जा गोजारुतजा अद्रिजामृतं बृहत् घृतं मिमिक्षिरे घृतमस्य जो निर्घृते श्रितो घृतमवस्य धाम अनश्वधमावहमादयस्व स्वाहा घृतं वृषभवक्षि हव्यम् समुद्रादोर्मिर्मधुमागुम् उदारदुपागुं शुना सममृतत्वमानट् घृतस्य नाम गुह्यं यदस्ति जिह्वा देवानामृतस्य नाभिः वयन्नाम प्रब्रवामा घृतेनास्मिन् यज्ञे धारयामा नमोभिः उपब्रह्मा शृणवच्छस्यमानं चतुःशृङ्गो ममेद्गौर एतत् चत्वारि शृङ्गात्रयो अस्य पादाद्वे शीर्षे सप्तहस्तासो अस्य त्रिधा बद्धो वृषभोरोरवीति महादेवो मर्त्यागुम् आविवेश
त्रिधाहितं पणिभिर्गुह्यमानं गविदेवासो घृतमन्वविन्दन् इन्द्र एककुं सूर्य एकं च जानवेनादेकगस्वधजानिष्टदक्षुः यो देवानां प्रथमं पुरस्ताद्विश्वाधियो रुद्र महर्षिः हिरण्यगर्भं पश्य ददायमानगुं सनो देवः शुभजा स्मृत्या संयुनक्तो यस्मात् परन्ना परमस्ति किञ्चिद् यस्मान्नाणीयो नद्यायोऽस्ति कश्चित् वृक्ष इव स्तब्धो दिवितिष्ठत्येकस्तेनेदं पूर्णं पुरुषेण सर्वम् न कर्मणा न प्रजया धनेन त्यागेणैके अमृतत्वमानशुः परेण न कन्निहितं गुहायां विभ्राजते तद्यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्थाः सन्न्यासयोगाद्यतयः शुद्धसत्त्वाः ते ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्ति सर्वे दक्षं विपापं परमेश्वभूतं यत्पुण्डरीकं पुरमध्यसर्गस्थम् तत्रापि दक्रं गगनं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वनारायणं देवमक्षरं परमं पदम् विश्वतः परमान्नित्यं विश्वन्नारायणगुं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवते पदिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम् नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मतत्त्वं नारायणः परः नारायणपरो ध्याताध्यानं नारायणः परः यच्च किञ्चिज्जगत्सर्वं दृश्यते श्रूयते पिबा अन्तर्बहिश्च तत्सर्वं याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवम् पद्मकोश प्रतीकाशगुं हृदयं चाप्यधो मुखम् अधो निष्ट्याभिदस्त्यान्तेनाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगुं शिलाभिस्तुलं वत्याकोशसन्निभम् तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतोमुखः स्वाग्रभग्विभजं तिष्ठन्नाहारमजरः कविः तिर्यगोर्ध्वमधशायी रश्मयस्तस्य सन्तता सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणीयोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्थाद् विद्युर्लेखे भास्वरः नीवारशोकवत्तन्वीपीताभास्रत्यणोपमा तस्याशिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिश्चेन्द्र सोऽक्षरः परमस्वराट् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् मेधा देवी जुषमाणा न आगाद् विश्वाचे भद्रासु मनस्यमाना त्वया जुष्टानुदमाना दुरुक्ता बृहद्वदेम विदथे सुवीराः त्वया जुष्टऋषिर्भवति देवि त्वया ब्रह्मा गतश्रीरुतत्वया त्वया जुष्टश्चित्रं विन्दते वसुसानो जुषस्वद्रविणो न मेधे मेधां महीन्द्रो ददातु मेधां देवी सरस्वती मेधां मे अश्विना बुभा वा धत्ता पुष्करस्रजा
अप्सराशु चया मेधा गंधर्वेशु चयन्मनः दैवीं मेधा सरस्वती सामा मेधा सुरभिर्दुषतागस्वाहा आमाम मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगति जगम्या ऊर्जस्वती पजसा बिन्दमाना सामा मेधा सुप्रदीकादुषन्दाम् मय मेधा मय प्रजा मयि यज्ञस्तेजो दधातु मय मेधा मय प्रजा मयीन्द्र इन्द्रियं दधातु मय मेधा मय प्रजा मय सूर्यो भ्राजो दधातु उभावामिन्द्राग्ने आहुवध्या उभा राधसस्सहमादयध्ये उभा दातारा विशागुम् रजीणामुभा वाजस्य हातजयहुवेवाम् अश्रवगुम् हिभोरिदावत्तरा वाम् विजा मातुरुतवाघा स्यालात् अथा सोमस्य प्रजति युवभ्यामिन्द्राग्ने स्तोमञ्जनयामि नव्यम् इन्द्राग्नेन मतिम् पुरो दासपत्नीरधोनुतम् सागमेकेन कर्मणा शुचिन्नस्तोमन्नवजातमद्येन्द्राग्नेर्त्रहणा दुषेथा उभाहि वागुं सुहवाजोहवीमिता वाजगुं सद्य उषदेधेष्ठा वयमुत्वा बधस्पदे रथन्न वाजसातये धिये भूषन्न युज्महे अथस्पथः परिपतिम् वचस्या कामेन कृतो अभ्यानटर्कम् स नो रासच्छुरुधश्चन्द्राग्राधियम् धियगुंसेषधादिप्रपोषा क्षेत्रस्य पतिना वियगुम् हितेनैव जयामसि गामश्वम् पोषयित्रवासनो मृडातीदृशे क्षेत्रस्य पते मधुमन्तमोर्मिन्धेनरिवपयो अस्मासु धुक्ष्वा मधुश्च्युतम् घृतमिव सुपोतमृतस्य नः पतयो मृडयन्तु अग्नेन सुपथा राजे अस्मान् विश्वानि देववयुतानि विद्वान् युजोध्यस्मज्जुहुराणमेन भोजिष्ठान् तेनव उक्तिम् विधेम आदेवानाम विबन्धामगन्मयच्छग्नवाम तदनु प्रवोढुम् अग्निर्विद्वान् स यजाच्छेदुहोतासो अध्वरान् सर्वोन् कल्पयाति यद्वाहिष्ठान् तदग्नये बृहदत्त विभावसो महिषी वत्वद्रयिस्त्वद्वाजा उदीरते अग्ने त्वम् पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पोश्च पृथ्वी बहुलान पूर्वे भवातो गायतनयाजसंयोः त्वमग्ने व्रतपासि देव आमर्त्येष्वा त्वं यज्ञेष्वेड्यः यद्वो वयम् प्रमिनाम व्रतानि विदुषान् देवा अविदुष्टरासः अग्निष्टद्विश्वमापृणाति विद्वान् जयभिर्देवागुम् ऋतुभिः कल्पयाति प्रसो अग्ने तवोतिभिः सुवीराभिस्तरति वाजकर्मभिः यस्य त्वगुम् सख्यमाविथा प्रहोत्रे पूर्व्यम् वचोऽग्नये भरता बृहत् विवाञ्ज्योतिगुंषि बिभ्रते न वेधसे अग्नेत्रीते वाजिना त्रिशतस्था तिस्रस्ते जिह्वारृतजातपूर्वीः तिस्र उते तनुवो देववाताभिर्नः पाहि गिरो अप्रयुच्छन् संवां कर्मणा समिषाहिनोमीन्द्रा विष्णो अपसस्पारे अस्य जुषेथां यज्ञं द्रविणं च धत्तमरिष्टैर्नः पथिभिः पारयन्त उभा जिज्ञथुर्न पराजयेथेन पराजिज्ञे अतरश्च नैनोः इन्द्रश्च विष्णो यदपस्पृथेथान् त्रेधा सहस्रं वितदैरजेथाम् त्रीण्या योगुं शितव जातवेदस्तिस्र आजानीरुषसस्ते अग्ने ताभिर्देवानामवो यक्षि विद्वानथा भवयजमानाय संयोः
अग्निस्त्रीणि त्रिधातोऽन्याक्षेति विदथा कविः सत्रीगुं रेकादशागुं इह यक्षच्च विप्रयच्च नो विप्रो दूतः परिष्कृतः नभन्तामन्यके समे इन्द्रा विष्णो दृगुम्भिताः शम्बरस्य नव पुरो नवतिष्णतिष्ठम् शतम् वर्चिनः सहस्रम् च साकगुम् हथो अप्रत्यसुरस्य वीरान् उत माता महिषमन्वेन दमीत्वा जहति पुत्र देवाः अथाब्रवीद् वृत्रमिन्द्रो हनिष्यन् सखे विष्णो वितरम् विक्रमस्व अभ्यस्थाद्विश्वाः पृतनाहराते सदग्निराहतदु सोम आह बृहस्पतिः सविता तन्म आह पूषामाधात् सुकृतस्य लोके यदक्रन्दः प्रथमम् जायमान उद्यान् समुद्रादुतवा पुरीषात् श्येणस्य पक्षा हरिणस्य बाहो उपस्तुतञ्जनिमतत्ते अर्वन् अपाम् पृष्ठमसि यो निरग्ने समुद्रमभितः पिन्वमानम् वर्धमानम् मह आच पुष्करम् दिवो मात्रया वरिणा प्रथस्व ब्रह्मजज्ञानम् प्रथमम् पुरस्ताद्विषी मदः सुरुच वेद आवह स बुद्धिया उपमा अस्य विष्ठाः सदश्च यो निमसदश्च विमः हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधार पृथिवीन्द्यामुदे माम् कस्मै देवाय हविषा विधेमा द्रप्सश्च स्कन्द पृथिवीमनोद्यामिमञ्च योनिमनुजश्च पूर्वः तृतीयोनिमनु सञ्चरन्तम् द्रप्सम् जुहोम्यनु सप्तहोत्राः नमो अस्तु सर्पेभ्यो ये के च पृथिवीमनो ये अन्तरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः ये गोरोचने दिवो ये वा सूर्यस्य रश्मिषो येषामप्सु सदः कृदन्तेभ्यः सर्पेभ्यो नमः या इषवो यातु धानाना ये वा वनस्पति गुम्रनो ये वा भटेषु शेरते तेभ्यः सर्पेभ्यो नमः ममाग्ने वर्चो विहवेष्वस्तु वयन्त्वेन्धानास्तनुवम् पुषेम मह्यन्नमन्ताम् प्रदिशश्चतस्रस्त्वयाध्यक्षेण मृतनादयेम मम देवा विहवे सन्तु सर्व इन्द्रावन्तो मरुतो विष्णुरग्निः ममान्तरिक्षमुरुगोपमस्तु मह्यम् वातः पवताङ्कामे अस्मिन् मयि देवाद्रविणमाजन्ताम् मय्याशीरस्तु मयि देवभूतिः दैव्या होतारावनिषन्त पूर्वेरिष्टास्यामतनुवासुवीराः मह्यम् यजन्तु मम यानि हव्याकोतिः सत्या मनसो मे अस्तु एनो मानिकाङ्कतमर्चनाहम् विश्वे देवासो अधिवोचता मे देवी षडुर्वीरुणः कृणोत विश्वे देवास इह वीरयध्वम् माहास्महि प्रजया मातनोभिर्मारथामद्विषते सोमराजन् अग्निर्मन्यम् प्रतिनुदन् पुरस्तादब्धो गोपाः परिपाहिनस्त्वम् प्रत्यञ्चायन्तु निगुतः पुनस्ते मयिषाम् चित्तम् प्रबुधा विनेशत् धाता धातृणाम् भुवनस्य यस्पतिर्देवगुम् सवितारमभिमातिशाहम् इमै यज्ञमश्विनो भा बृहस्पतिर्देवाः पान्तु यजमानन्यर्थात् पुरुव्यजानो महिषः शर्म यगुम् सदस्मिन् हवे पुरुहूतः पुरुक्षो स नः प्रजायै हर्यश्व मृणयेन्द्रमानो रीरिषो मापराधाः येन सपत्नाः पते भवन्त्विन्द्राग्निभ्यामवबाधामहेतान् वसवो रुद्रा आदित्या उपरि स्पृशम् मोग्रन्थे तारमधिराजमक्रन्
अर्वाञ्चमिन्द्रममुतो हवामहे योगो जिद्धनजिदश्वजिद्यः इमन्नो यज्ञं विहवे जुषस्वास्य कर्म हरिवो मेदिनं त्वा यदा कूतात् समसुश्रोद्धृतो वा मनसो वा संभृतं चक्षुषो वा तमनुप्रेह सुकृतस्य लोकं यत्र ऋषजः प्रथमजाये पुराणाः एतकुंसदस्थ परिते ददामि यमावः आच्छेवधिञ्जातवेदाः अन्वागन्ता यज्ञपतिर्वो अस्तदग्स्म जानीत परमे व्योमन् जानीता देनं परमे व्योमन् देवा सदस्था विदरूपमस्य यदा गच्छात् पथिभिर्देव जानैरिष्टा पूर्ते कृणुता दाविरस्मै सम्रच्य बद्धमनु सम्प्रजाताग्ने पथो देवयानान् कृणुध्वम् अस्मिन् सधस्थे अध्युत्तरस्मिन् विश्वे देवा यजमानश्च सीदत प्रस्तरेण परिधिना आसृजा वेद्या च बर्हिषा रचे मै यज्ञं नो वः सुवर्देवेषु गन्तवे यदेष्टं यत्परादानं यद्धत्तं या च दक्षिणा तदग्निर्वैश्वकर्मणः सुवर्देवेषु नो दधत् येन सहस्रं वहसि येनाग्ने सर्ववेदसाम् तेने मै यज्ञं नो वः सुवर्देवेषु गन्तवे येनाग्ने दक्षिणा युक्ता यज्ञं वहन्त्युत्विजः तेने मै यज्ञं नो वः सुवर्देवेषु गन्तवे येनाग्ने सुकृतः पथामधोर्धाराव्यानशुः तेने मै यज्ञं नो वः सुवर्देवेषु गन्तवे यत्र धारा अनपेतामधोर्घृतस्य तयाः तदग्निर्वैश्वकर्मणः सुवर्देवेषु नो दधत् सुवामेतानि हवेगुंषि भवन्ति एतावन्तो वै देवानागुं सवाः त एवास्मै सवान् प्रयच्छन्ति त एन गुं सुवन्ते अग्निरेवैनं गृहपतीनागुं सुवते सोमो वनस्पतीनां रुद्रः पशूनां बृहस्पतिर्वाचाम् इन्द्रो ज्येष्ठानाम् मित्रः सत्यानाम् वरुणो धर्मपतीनाम् एतदेव सर्वं भवति सवितात्वा प्रसवानागुं सुवतामिति हस्तं गृह्णाति प्रसूत्यै एते वा देव सुवस्थेत्याः यथा यजुरेवैतत् महते क्षत्राय महत आधिपत्याय महते जानराज्यायेत्याह आशिषमेवैतामाशास्ते एषवो भरत राजा सोमोऽस्माकं ब्राह्मणानागुं राजेत्याह तस्मात् सोमराजानो ब्राह्मणाः प्रदित्यन्नाम राज्यमधायेत्याह राज्यमेवास्मिन् प्रतिदधाति स्वान्तनुवं वरुणो अधिश्रेदित्याह वरुणसवमेवावरुन्धे शुचेर्मित्रस्य व्रत्या अभूमेत्याह शुचिमेवैनं व्रत्यं करोति अमन्महिमहतरदस्य नामेत्याह मनुत एवैनम् सर्वे व्राता वरुणस्य भूवन् नित्याः सर्वव्रातमेवैनं करोति मिमित्र एवैररातिमतारेदित्याः रातिमेवैनं तारयति असौषदन्तयज्ञजारतेनेत्याः स्वदयत्येवैनं व्युत्रितो जरिमाणन्न आनडित्याः आयुरेवास्मिन् दधाति द्वाभ्यां विमृष्टे द्विपाद्यजमानः प्रतिष्ठित्यै अग्निशोमीयश्च चैकादशकपालस्य देवसुवाञ्च हविषामग्नये स्विष्टकृते समवद्यति देवताभिरेवैनमुभयतः परिगृह्णाति
विष्णु क्रमान् क्रमते विष्णुरेव भूत्वे मां लोकान् अभिजयति वसूनां त्वाधीतेन रुद्राणामूर्म्याम् आदित्यानां तेजसा विश्वेशां देवानां क्रतुना मरुतामेम्ना जुहोमि स्वाहा अभिभूतिरहमागमम् इन्द्रसखा स्वायुधः आश्वाशासु दुःशह इदं वर्चो अग्निना दत्तमागात् यशो भर्गः सह ओजो बलं च दीर्घायुत्वाय शतशारदाय प्रतिगृह्णामि महते वीर्याय आयुरसि विश्वायुरसि सर्वायुरसि सर्वमायुरसि सर्वं मायुर्भूयात् सर्वमायुर्गेशं भूर्भुवः सुमः अग्निर्धर्मेणान्नादः मृत्युर्धर्मेणान्नपतिः ब्रह्मक्षत्रज्ञः स्वाहा प्रजापतिः प्रणेता बृहस्पतिः पुर एता यमः पन्थाः चन्द्रमाः पुनरसु स्वाहा अग्निरन्नादोन्नपतिः अन्नाद्यमस्मिन् यज्ञे यजमानाय ददातु स्वाहा सोमो राजा राजपतिः राज्यमस्मिन् यज्ञे यजमानाय ददातु स्वाहा वरुणः सम्राट् सम्राट्पतिः साम्राज्यमस्मिन् यज्ञे यजमानाय ददातु स्वाहा मित्रः क्षत्रं क्षत्रपतिः क्षत्रमस्मिन् यज्ञे यजमानाय ददातु स्वाहा इन्द्रो बलं बलपतिः बलमस्मिन् यज्ञे यजमानाय ददातु स्वाहा बृहस्पतिर्ब्रह्म ब्रह्मपतिः ब्रह्मास्मिन् यज्ञे यजमानाय ददातु स्वाहा सविता राष्ट्रगुं राष्ट्रपतिः राष्ट्रमस्मिन् यज्ञे यजमानाय ददातु स्वाहा पूषा विषां विट्पतिः विषमस्मिन् यज्ञे यजमानाय ददातु स्वाहा सरस्वती पुष्टिः पुष्टिपत्नी पुष्टिमस्मिन् यज्ञे यजमानाय ददातु स्वाहा त्वष्टा पशूनां मिथुना नागं रूपग्रद्रूपपतिः रूपेणास्मिन् यज्ञे यजमानाय पशून् ददातु स्वाहा अश्विना हविरिन्द्रियं नमुचेर्धिया सरस्वती आशुक्रमासुराद्वसो मघमिन्द्राय जभ्रिरे यमश्विना सरस्वती हविषेन्द्रमवर्धयन् सबिभेदबलं मघम् नमु चा वासुरे स च तमिन्द्रं पशवः स च अश्विनोभा सरस्वती दधाना अभ्यनोषता हविषा यज्ञमिन्द्रियं य इन्द्र इन्द्रियं दधुः सविता वरुणो भगः ससुत्रामा हविष्पतिः यजमानाय सश्चत सविता वरुणो दधत् यजमानाय दाशुषे आदत्त नमुचेर्वसु सुत्रामा बलमिन्द्रियं वरुणः क्षत्रमिन्द्रियं भगेन सविताश्रियं सुत्रामा यशसा बलं नधाना यज्ञमाशत अश्विना गोभिरिन्द्रियं अश्वेभिर्वीर्यं बलं हविषेन्द्रगुं सरस्वती यजमानमवर्धयन् ताना सत्या सुपेशसा हिरण्यवर्तनी नरा सरस्वती हविष्पती इन्द्रकर्म सुनोवता ताभिषजा सुकर्मणा सा सुदुःखा सरस्वती सवृत्रः शतक्रतुः इन्द्राय दधुरिन्द्रियम् शिगुम्हे अव्याघ्र उदया प्रदाकौ त्रिशरग्नौ ब्राह्मणे सूर्येजा इन्द्रय्या देवी सुभगा जजाना सा न आगन्वर्चसा संविदाना या राजन्ये दन्दभावायतायाम् अश्वस्य क्रन्द्ये पुरुषस्य मायौ इन्द्रय्या देवी सुभगा जजाना सा न आगन्वर्चसा संविदाना या हस्तिनि द्वीपिनि या हिरण्ये
त्रिशिरश्वेषु पुरुषेषु गोषु इन्द्रय्या देवी सुभगा दधाना सान आगन्वर्चसा संविधाना रथे अक्षेषु वृषभस्य वाजे वाते पर्जन्ये वरुणस्य शुष्मे इन्द्रय्या देवी सुभगा दधाना सान आगन्वर्चसा संविधाना राडसि विराडसि सम्राडसि स्वराडसि इन्द्राय त्वा तेजस्वते तेजस्वन्तग्रश्रीणामि इन्द्राय त्वौजस्वत ओजस्वन्तग्रश्रीणामि इन्द्राय त्वापजस्वते पजस्वन्तग्रश्रीणामि इन्द्राय त्वाजुष्मद आजुष्मन्तग्रश्रीणामि तेजोऽसि तत्ते प्रयच्छामि तेजस्वदस्तु मे मुखम् तेजस्वच्छिरोऽस्तु मे तेजस्वान विश्वतः प्रत्यङ् तेजसा संप्रवृद्धिमा ओजोऽसि तत्ते प्रयच्छामि ओजस्वदस्तु मे मुखम् ओजस्वच्छिरोऽस्तु मे ओजस्वान विश्वतः प्रत्यङ् ओजसा संप्रवृद्धिमा पयोऽसि तत्ते प्रयच्छामि पयस्वदस्तु मे मुखम् पयस्वच्छिरोऽस्तु मे पयस्वान विश्वतः प्रत्यङ् पयसा संविवृद्धिमा आजुरसि तत्ते प्रयच्छामि आजुष्मदस्तु मे मुखम् आजुष्मच्छिरोऽस्तु मे आजुष्मान विश्वतः प्रत्यङ् आजुषा संविवृद्धिमा इममग्न आजुषे वर्तसे गृधि प्रियगुं रेतो वरुण सोमराजन् मा देवास्मा अदिते शर्म यच्छ विश्वे देवा जरदष्टिर्यथा सत् आजुरसि विश्वाजुरसि सर्वाजुरसि सर्वमाजुरसि यतो वातो मनोजवाः यतः क्षरन्ति सिन्धवः तासां त्वा सर्वासागुं रुचा अभिषिञ्चामि वर्चसा समुद्र इवासि गम्भना सोम इवास्यदाभ्यः अग्निरिव विश्वतः प्रत्यङ् सूर्य इव ज्योतिषा विभोः अपायो द्रवणे रसः तमहमस्मामुष्यायणाय तेजसे ब्रह्मवर्चसाय गृह्णामि अपाय ऊर्मौरसः तमहमस्मामुष्यायणाय ओजसे वीर्याय गृह्णामि अपायो मध्यतो रसः तमहमस्मामुष्यायणाय पुष्ट्यै प्रजननाय गृह्णामि अपायो यज्ञयो रसः तमहमस्मामुष्यायणाय आयुषे दीर्घायुत्वाय गृह्णामि एतेन वारमन वारमेत एतेन वारम पारम पारमन वारमेत एतेन वारम पारम् अनवारम पारम पारमन वारमन वारम पारम् प्रप्रापारमन वारमन वारम पारम् प्रा अपारम् प्रप्रापारम पारम् प्रप्लवन्ते प्लवन्ते प्रापारम पारम् प्रप्लवन्ते प्रप्लवन्ते प्लवन्ते प्रप्रप्लवन्ते ये ये प्लवन्ते प्रप्रप्लवन्ते ये प्लवन्ते ये ये प्लवन्ते प्लवन्ते ये संवत्सरगुं संवत्सरं ये प्लवन्ते प्लवन्ते ये संवत्सरं ये संवत्सरगुं संवत्सरं ये ये संवत्सरमुपयन्त्युपयन्ति संवत्सरं ये ये संवत्सरमुपयन्ति
संवत्सरमुपयन्त्युपयन्ति संवत्सरगुं संवत्सरमुपयन्ति यद्यदुपयन्ति संवत्सरगुं संवत्सरमुपयन्ति यत् संवत्सरमिति संवत्सरम् उपयन्ति यद्यदुपयन्त्युपयन्ति यद्बृहद्रथन्तरे बृहद्रथन्तरे यदुपयन्त्युपयन्ति यद्बृहद्रथन्तरे उपयन्ति यत्युपायन्ति यद्बृहद्रथन्तरे बृहद्रथन्तरे यद्यद्बृहद्रथन्तरे अन्वर्जेयुरन्वर्जेयुर्बृहद्रथन्तरे यद्यद्बृहद्रथन्तरे अन्वर्जेयुः बृहद्रथन्तरे अन्वर्जेयुरन्वर्जेयुर्बृहद्रथन्तरे बृहद्रथन्तरे अन्वर्जेयुर्यथा यथा अन्वर्जेयुर्बृहद्रथन्तरे बृहद्रथन्तरे अन्वर्जेयुर्यथा बृहद्रथन्तरे इति बृहत् रथन्तरे अन्वर्जेयुर्यथा यथा अन्वर्जेयुरन्वर्जेयुर्यथा मध्ये मध्ये यथा अन्वर्जेयुरन्वर्जेयुर्यथा मध्ये अन्वर्जेयुरित्यनो अर्जेयुः यथा मध्ये मध्ये यथा यथा मध्ये समुद्रस्य समुद्रस्य मध्ये यथा यथा मध्ये समुद्रस्य मध्ये समुद्रस्य समुद्रस्य मध्ये मध्ये समुद्रस्य प्लवं प्लवगुं समुद्रस्य मध्ये मध्ये समुद्रस्य प्लवं समुद्रस्य प्लवं प्लवगुं समुद्रस्य समुद्रस्य प्लवमन्वर्जेयुरन्वर्जेयुः प्लवगुं समुद्रस्य समुद्रस्य प्लवमन्वर्जेयुः प्लवमन्वर्जेयुरन्वर्जेयुः प्लवं प्लवमन्वर्जेयुस्तादृक्तादृगन्वर्जेयुः प्लवं प्लवमन्वर्जेयुस्तादृक् अन्वर्जेयुस्तादृक्तादृगन्वर्जेयुरन्वर्जेयुस्तादृक्तत्तत्तादृगन्वर्जेयुरन्वर्जेयुस्तादृक्तत् अन्वर्जेयुरित्यनो अर्जेयुः तादृक्तत्तत्तादृक्तादृक्तदनुत्सर्गमनुत्सर्गं तत्तादृक्तादृक्तदनुत्सर्गम् तदनुत्सर्गमनुत्सर्गं तत्तदनुत्सर्गं बृहद्रथन्तराभ्यां बृहद्रथन्तराभ्यामनुत्सर्गं तत्तदनुत्सर्गं बृहद्रथन्तराभ्याम् अनुत्सर्गं बृहद्रथन्तराभ्यां बृहद्रथन्तराभ्यामनुत्सर्गमनुत्सर्गं बृहद्रथन्तराभ्यामित्वेत्वा बृहद्रथन्तराभ्यामनुत्सर्गमनुत्सर्गं बृहद्रथन्तराभ्यामित्वा अनुत्सर्गमित्यनुत् सर्गम् बृहद्रथन्तराभ्यामित्वेत्वा बृहद्रथन्तराभ्यां बृहद्रथन्तराभ्यामित्वा प्रतिष्ठां प्रतिष्ठामित्वा बृहद्रथन्तराभ्यां बृहद्रथन्तराभ्यामित्वा प्रतिष्ठां बृहद्रथन्तराभ्यामिति बृहद्रथन्तराभ्याम् इत्वा प्रतिष्ठां प्रतिष्ठामित्वेत्वा प्रतिष्ठां गच्छन्ति गच्छन्ति प्रतिष्ठामित्वेत्वा प्रतिष्ठां गच्छन्ति प्रतिष्ठां गच्छन्ति गच्छन्ति प्रतिष्ठां प्रतिष्ठां गच्छन्ति सर्वेभ्यः सर्वेभ्यो गच्छन्ति प्रतिष्ठां प्रतिष्ठां गच्छन्ति सर्वेभ्यः प्रतिष्ठामिति प्रतिष्ठां गच्छन्ति सर्वेभ्यः सर्वेभ्यो गच्छन्ति गच्छन्ति सर्वेभ्यो वै वै सर्वेभ्यो गच्छन्ति गच्छन्ति सर्वेभ्यो वै सर्वेभ्यो वै वै सर्वेभ्यः सर्वेभ्यो वै कामेभ्यः कामेभ्यो वै सर्वेभ्यः सर्वेभ्यो वै कामेभ्यः वै कामेभ्यः कामेभ्यो वै वै कामेभ्यः सन्धिः सन्धिः कामेभ्यो वै वै कामेभ्यः सन्धिः कामेभ्यः सन्धिः सन्धिः कामेभ्यः कामेभ्यः सन्धिर्दुहे दुहे सन्धिः कामेभ्यः कामेभ्यः सन्धिर्दुहे सन्धिर्दुहे दुहे सन्धिः सन्धिर्दुहे तत्तद्दुहे सन्धिः सन्धिर्दुहे तत् सन्धिरिति सन्धिः दुहे तत्तद्दुहे दुहे तद्यजमाना यजमानास्तद्दुहे दुहे तद्यजमानाः तद्यजमाना यजमानास्तत्तद्यजमानाः सर्वान् सर्वान् यजमानास्तत्तद्यजमानाः सर्वान् यजमानाः सर्वान् सर्वान् यजमाना यजमानाः सर्वान् कामान् कामान् सर्वान् यजमाना यजमानाः सर्वान् कामान् सर्वान् कामान् कामान् सर्वान् सर्वान् कामानवाव कामान् सर्वान् सर्वान् कामानवा कामानवाव कामान् कामानवरुन्धते रुन्धते भगामान् कामानवरुन्धते
अवरुन्धते रुन्धते वावरुन्धते रुन्धत इति रुन्धते एष वै विभोर्नाम यज्ञः सर्वगं हवै तत्र विभवते यत्रैतेन यज्ञेन यजन्ते एष वै प्रभोर्नाम यज्ञः सर्वगं हवै तत्र प्रभु भवति यत्रैतेन यज्ञेन यजन्ते एष वा ऊर्जस्वान्नाम यज्ञः सर्वगं हवै तत्रोर्जस्वद्भवति यत्रैतेन यज्ञेन यजन्ते एष वै पयस्वान्नाम यज्ञः सर्वगं हवै तत्र पयस्वद्भवति यत्रैतेन यज्ञेन यजन्ते एष वै विधृतो नाम यज्ञः सर्वगं हवै तत्र विधृतं भवति यत्रैतेन यज्ञेन यजन्ते एष वै व्यावृत्तो नाम यज्ञः सर्वगं हवै तत्र व्यावृत्तं भवति यत्रैतेन यज्ञेन यजन्ते एष वै प्रतिष्ठितो नाम यज्ञः सर्वगं हवै तत्र प्रतिष्ठितं भवति यत्रैतेन यज्ञेन यजन्ते एष वै तेजस्वी नाम यज्ञः सर्वगं हवै तत्र तेजस्वी भवति यत्रैतेन यज्ञेन यजन्ते एष वै ब्रह्मवर्चसी नाम यज्ञः आह वै तत्र ब्राह्मणो ब्रह्मवर्चसी जायते यत्रैतेन यज्ञेन यजन्ते एष वा अतिव्याधि नाम यज्ञः आह वै तत्र राजन्योऽतिव्याधि जायते यत्रैतेन यज्ञेन यजन्ते एष वै दीर्घो नाम यज्ञः दीर्घायुषो हवै तत्र मनुष्या भवन्ति यत्रैतेन यज्ञेन यजन्ते एष वै क्लृप्तो नाम यज्ञः कल्पते हवै तत्र प्रजाभ्यो योगक्षेमः यत्रैतेन यज्ञेन यजन्ते यत्रैतेन यज्ञेन यजन्ते सभे यो युवेत्याह यो वै पूर्ववयसी स सभे यो युवः तस्माद्युवा पुमान् प्रियो भावुकः आस्य यजमानस्य वीरो जायतामित्याह आह वै तत्र यजमानस्य वीरो जायते यत्रैतेन यज्ञेन यजन्ते निकामे निकामेनः पर्जन्यो वर्षत्वित्याह निकामे निकामे हवै तत्र पर्जन्यो वर्षति यत्रैतेन यज्ञेन यजन्ते फलिन्यो न ओषधयः पच्यन्तामित्याह फलिन्यो हवै तत्र औषधयः पच्यन्ते यत्रैतेन यज्ञेन यजन्ते योगक्षेमो नः कल्पतामित्याह कल्पते हवै तत्र प्रजाभ्यो योगक्षेमः यत्रैतेन यज्ञेन यजन्ते श्रियमेवावरुन्धे शीते वाते पुनर्निवेत्याह क्षेमो वै राष्ट्रस्य शीतो वातः क्षेममेवावरुन्धे विमे त्वा पयस्वतीम् देवानां धेनुकं सुदघामनपस्फुरन्ते इन्द्रः सोमं पिबतु क्षेमो अस्तु नः हरिः ॐ।